श्री गणेशाय नमः। अथ श्री हनुमति स्तोत्रम्। अस्य श्री हनुमति दिव्यस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः, श्रीराम ऋषिः, श्री हनुमान देवता, आञ्जनेयीति शक्तिः, वातात्मजेति दैवतं बीजं, श्री हनुमतिनिति मन्त्रः, श्री हनुमति स्तोत्रजपे विनियोगः। ध्यानम्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं, नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृताम्, हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलाम्, बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः, केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः, ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः, शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः, ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः, मातृगर्भस्थनरनो हरिध्यानपरायणः, श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः, वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः, कालेन सह युद्धार्थो कालदण्डप्रहारकः, कालकिङ्करहारी च कालान्तकविर्मर्दनः, नखायुधः सर्वजयो रणेश्वरो भुजायुधः, शैलविक्षेपकभुजो सेवकः पाटघट्टनः, वालपाशयुधो द्रष्टा युधः परमसाहसः, निरायुधजयो योद्धा वनजी हीरपुङ्गवः, अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः, ईशानविग्रह किन्न नरेशो गन्धर्वनाशनः, अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः, पुरन्दरधनुश्छेता मातले मदभञ्जनः, ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः, ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः, योगनिद्रासक्रिमना जगत्संहारकारकः, विष्णोरागमनोपायः कारणः पुनरुज्झितः, नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः, स्वबलाबलसंज्ञातः कामरूपी महोन्नतः, पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः, वनैचरो वायुवेगी सुग्रीवराज्यकारणः, वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः, समुद्रतरणच्छाया ग्राहावीक्षूरशक्तिहा, सीतासुवेषणः शुद्धो पावनः पवनोऽनलः, अतिप्रविद्धो गुणवान् जानकी शोकनाशनः, दशग्रीववनोत्पाटी वनपालकनिर्जितः, बहुरूपो बृहद्रूपो जरामरणवर्जितः, रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा, वक्रनासो सुरघ्नश्च राजोहासहरूपधृक्, शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित्। रक्तरोह्माह्वरयरिपुः शतजिह्वाख्यसूदनः। चन्द्राभां चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतां हस्ताभ्यामवलम्ब्य चाञ्जलिमधु हारावलीकुण्डलां बिभ्रद्दीर्घशिखां प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः मातृगर्भस्थनरनो हरिध्यानपरायणः श्रोणनक्षत्रजः सूर्या गिलिनः कपिवल्लभः वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः कालेन सह युद्धार्थो कालदण्डप्रहारकः कालकिङ्करहारी च कालान्तकविर्मर्दनः नखायुधः सर्वजयो रणेश्वरो भुजायुधः शैलविक्षेपकभुजो सेवकः पाटघट्टनः वालपाशयुधो द्रष्टा युधः परमसाहसः निरायुधजयो योद्धा वनजीहीरपुङ्गवः अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः पुरन्दरधनुश्छेता मातले मदभञ्जनः ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः योगनिद्रासक्रिमना जगत्संहारकारकः विष्णोरागमनोपायः कारणः पुनरुज्झितः नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः स्वबलाबलसंज्ञातः कामरूपी महोन्नतः पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः वनेचरो वायुवेगी सुग्रीवराज्यकारणः वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः समुद्रतरणच्छाया ग्राहावीक्षूरशक्तिहा सीतासुवेषणः शुद्धो पावनः पवनो नलः अतिप्रविद्धो गुणवान् जानकी शोकनाशनः दशग्रीववनोत्पाटी वनपालकनिर्जितः बहुरूपो बृहद्रूपो जरामरणवर्जितः रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा वक्रनासो सुरघ्नश्च राजोहासहरूपधृक् शार्दूलमुखजितवङ्गा रोमहा दीर्घजिह्वजित् रक्तरोह्माह्वरयरिपुः शतजिह्वाख्यसूदनः चन्द्राभां चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतां हस्ताभ्यामवलम्ब्य चाञ्जलिमधु हारावलीकुण्डलां बिभ्रद्दीर्घशिखां प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः मातृगर्भस्थनरनो हरिध्यानपरायणः श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः कालेन सह युद्धार्थो कालदण्डप्रहारकः कालकिङ्करहारी च कालान्तकविर्मर्दनः नखायुधः सर्वजयो रणेश्वरो भुजायुधः शैलविक्षेपकभुजो सेवकः पाटघट्टनः वालपाशयुधो द्रष्टा युधः परमसाहसः निरायुधजयो योद्धा वनजीहीरपुङ्गवः अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः पुरन्दरधनुश्छेता मातले मदभञ्जनः ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः योगनिद्रासक्रिमना जगत्संहारकारकः विष्णोरागमनोपायः कारणः पुनरुच्चितः नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः स्वबलाबलसंज्ञातः कामरूपी महोन्नतः पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः वनेचरो वायुवेगी सुग्रीवराज्यकारणः वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः समुद्रतरणच्छाया ग्राहावीक्षूरशक्तिः सीतासुवेषणः शुद्धो पावनः पवनो नलः अतिप्रविद्धो गुणवान् जानकी शोकनाशनः दशग्रीववनोत्पाटी वनपालकनिर्जितः बहुरूपो बृहद्रूपो जरामरणवर्जितः रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा वक्रनाशो सुरघ्नस्य राजोहासहरूपधृक् शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित् रक्तरोह्माह्वरयरिपुः शतजिह्वाख्यसूदनः चन्द्राभां चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतां हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलां बिभ्रद्दीर्घशिखां प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः मातृगर्भस्थनरनो। हरिध्यानपरायणः। षोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः। वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः। कालेन सह युद्धार्थो कालदण्डप्रहारकः। कालकिङ्करहारी च कालान्तकविर्मर्दनः। नखायुधः सर्वजयो रणेश्वरो भुजायुधः। शैलविक्षेपकभुजो शेवकः पाटघट्टनः। वालपाशयुधो द्रष्टा युधः परमसाहसः। निरायुधजयो योद्धा वनजी हीरपुङ्गवः। अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः। ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः। अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः। पुरन्दरधनुश्छेता मातले मदभञ्जनः। ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः। ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः। योगनिद्रा सक्रिमना जगत्संहारकारकः। विष्णोरागमनोपायः कारणः पुनरुत्थितः। नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः। स्वबलाबलसंज्ञातः कामरूपी महोन्नतः। पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः। वनेचरो वायुवेगी सुग्रीवराज्यकारणः। वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः। समुद्रतरणच्छाया ग्राहावीक्षुरशक्तिः। सीतासुवेषणः शुद्धो पावनः पवनो नलः। अतिप्रविद्धो गुणवान् जानकी शोकनाशनः। दशग्रीववनोत्पाटी वनपालकनिर्जितः। बहुरूपो बृहद्रूपो जरामरणवर्जितः। रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा। वक्रनाशो सुरघ्नस्य राजोहासहरूपधृक्। शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित्। रक्तरोमाह्वरयरिपुः शतजिह्वाख्यसूदनः। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं। नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतां। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलां। बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः। केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः। ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः। शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः। ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः। मातृगर्भस्थनरनो हरिध्यानपरायणः। षोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः। वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः। कालेन सह युद्धार्थो कालदण्डप्रहारकः। कालकिङ्करहारी च कालान्तकविर्मर्दनः। नखायुधः सर्वजयो रणेश्वरो भुजायुधः। शैलविक्षेपकभुजो सेवकः पाटघट्टनः। वालपाशयुधो द्रष्टा युधः परमसाहसः। निरायुधजयो योद्धा वनजी हीरपुङ्गवः। अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः। ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः। अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः। पुरन्दरधनुश्छेता मातले मदभञ्जनः। ब्रह्मास्त्रस्तम्भनो रौद्रा बाणनिर्हरणोऽनिलः। ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः। योगनिद्रा सकृमना जगत्संहारकारकः। विष्णोरागमनोपायः कारणः पुनरुत्थितः। नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः। स्वबलाबलसंज्ञातः कामरूपी महोन्नतः। पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः। वनेचरो वायुवेगी सुग्रीवराज्यकारणः। वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः। समुद्रतरणच्छाया ग्राहावीक्षुरशक्तिहा। सीतासुवेषणः शुद्धो पावनः पवनो नलः। अतिप्रविद्धो गुणवान् जानकी शोकनाशनः। दशग्रीववनोत्पाटी वनपालकनिर्जितः। बहुरूपो बृहद्रूपो जरामरणवर्जितः। रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा। वक्रनाशो सुरघ्नस्य राजोहासहरूपधृक्। शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित्। रक्तरोमाह्वरयरिपुः शतजिह्वाख्यसूदनः। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं। नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृताम्। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलाम्। बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः। केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः। ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः। शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः। ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः। मातृगर्भस्थनरनो हरिध्यानपरायणः। श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः। वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः। कालेन सह युद्धार्थो कालदण्डप्रहारकः। कालकिङ्करहारी च कालान्तकविर्मर्दनः। नखायुधः सर्वजयो रणेश्वरो भुजायुधः। शैलविक्षेपकभुजो सेवकः पाटघट्टनः। वालपाशयुधो द्रष्टा युधः परमसाहसः। निरायुधजयो योद्धा वनजी हीरपुङ्गवः। अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः। ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः। अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः। पुरन्दरधनुश्छेता मातले मदभञ्जनः। ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः। ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः। योगनिद्रा सकृमना जगत्संहारकारकः। विष्णोरागमनोपायः कारणः पुनरुज्झितः। नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः। स्वबलाबलसंज्ञातः कामरूपी महोन्नतः। पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः। वनेचरो वायुवेगी सुग्रीवराज्यकारणः। वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः। समुद्रतरणच्छाया ग्राहावीक्षुरशक्तिहा। सीतासुवेषणः शुद्धो पावनः पवनो नलः। अतिप्रविद्धो गुणवान् जानकी शोकनाशनः। दशग्रीववनोत्पाटी वनपालकनिर्जितः। बहुरूपो बृहद्रूपो जरामरणवर्जितः। रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा। वक्रनाशो सुरघ्नश्च राजोहासहरूपधृक्। शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित्। रक्तरोमाह्वरयरिपुः शतजिह्वाख्यसूदनः। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं। नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतां। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलां। बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः। केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः। ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः। शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः। ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः। मातृगर्भस्थनरनो हरिध्यानपरायणः। श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः। वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः। कालेन सह युद्धार्थो कालदण्डप्रहारकः। कालकिङ्करहारी च कालान्तकविर्मर्दनः। नखायुधः सर्वजयो रणेश्वरो भुजायुधः। शैलविक्षेपकभुजो सेवकः पाटघट्टनः। वालपाशयुधो द्रष्टा युधः परमसाहसः। निरायुधजयो योद्धा वनजीहीरपुङ्गवः। अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः। ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः। अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः। पुरन्दरधनुश्छेता मातले मदभञ्जनः। ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः। ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः। योगनिद्रा सकृमना जगत्संहारकारकः। विष्णोरागमनोपायः कारणः पुनरुज्झितः। नक्ताञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः। स्वबलाबलसंज्ञातः कामरूपी महोन्नतः। पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः। वनेचरो वायुवेगी सुग्रीवराज्यकारणः। वाली हननकृत्प्राज्ञः रामेष्टः कपिसत्तमः। समुद्रतरणच्छाया ग्राहावीक्षुरशक्तिहा। सीतासुवेषणः शुद्धो पावनः पवनो नलः। अतिप्रविद्धो गुणवान् जानकी शोकनाशनः। दशग्रीववनोत्पाटी वनपालकनिर्जितः। बहुरूपो बृहद्रूपो जरामरणवर्जितः। रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा। वक्रनाशो सुरघ्नश्च राजोहासहरूपधृक्। शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित्। रक्तरोमाह्वरयरिपुः शतजिह्वाख्यसूदनः। चन्द्राभां चरणारविन्दयुगलं कौपीनमौञ्जीधरं। नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृताम्। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलाम्। बिभ्रद्दीर्घशिखां प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः। केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः। ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः। शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः। ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः। मातृगर्भस्थनरनो हरिध्यानपरायणः। श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः। वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः। कालेन सह युद्धार्थो कालदण्डप्रहारकः। कालकिङ्करहारी च कालान्तकविर्मर्दनः। नखायुधः सर्वजयो रणेश्वरो भुजायुधः। शैलविक्षेपकभुजो सेवकः पाटघट्टनः। वालपाशयुधो द्रष्टा युधः परमसाहसः। निरायुधजयो योद्धा वनजी हीरपुङ्गवः। अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः। ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः। अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः। पुरन्दरधनुश्छेता मातले मदभञ्जनः। ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः। ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः। योगनिद्राशक्रिमना जगत्संहारकारकः। विष्णोरागमनोपायः कारणः पुनरुत्थितः। नक्ताञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः। स्वबलाबलसंज्ञातः कामरूपी महोन्नतः। पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः। वनेचरो वायुवेगी सुग्रीवराज्यकारणः। वाली हननकृत्प्राज्ञः रामेष्टः कपिसत्तमः। समुद्रतरणच्छाया। ग्राहावीक्षुरशक्तिहा सीतासुवेषणः शुद्धो पावनः पवनो नलः अतिप्रविद्धो गुणवान् जानकी शोकनाशनः दशग्रीववनोत्पाटी वनपालकनिर्जितः बहुरूपो बृहद्रूपो जरामरणवर्जितः रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा वक्रनाशो सुरघ्नश्च राजोहासहरूपधृक् शार्दूलमुखजिद्वङ्गा रोमहा दीर्घजिह्वजित् रक्तरोह्माह्वरयरिपुः शतजिह्वाख्यसूदनः चन्द्राभां चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतां हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलां बिभ्रद्दीर्घशिखां प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः मातृगर्भस्थनरनो हरिध्यानपरायणः श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः कालेन सह युद्धार्थो कालदण्डप्रहारकः कालकिङ्करहारी च कालान्तकविर्मर्दनः नखायुधः सर्वजयो रणेश्वरो भुजायुधः शैलविक्षेपकभुजो सेवकः पाटघट्टनः वालपाशयुधो द्रष्टा युधः परमसाहसः निरायुधजयो योद्धा वनजी हीरपुङ्गवः अचेतसरसिर्भूता रक्षकोऽनन्तविग्रहः ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः पुरन्दरधनुश्छेता मातले मदभञ्जनः ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः योगनिद्रासकृमना जगत्संहारकारकः विष्णोरागमनोपायः कारणः पुनरुत्थितः नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः स्वबलाबलसंज्ञातः कामरूपी महोन्नतः पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः वनेचरो वायुवेगी सुग्रीवराज्यकारणः वाली हननकृत्प्राज्ञः रामेष्टः कपिसत्तमः समुद्रतरणच्छाया ग्राहावीक्षुरशक्तिहा सीतासुवेषणः शुद्धो पावनः पवनो नलः अतिप्रविद्धो गुणवान् जानकी शोकनाशनः दशग्रीववनोत्पाटी वनपालकनिर्जितः बहुरूपो बृहद्रूपो जरामरणवर्जितः रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा। वक्रनासो सुरघ्नश्च राजोहासहरूपधृक्। शार्दूलमुखजिद्वङ्ग रोमहा दीर्घजिह्वजित् रक्तरोह्माह्वरयरिपुः शतजिह्वाख्यसूदनः। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृताम् हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलां बिभ्रद्दीर्घशिखां प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ हनुमाञ्जनासूनुर्वायुपुत्रो महाबलः केसरी नन्दनः श्रीमान् विश्वकर्मार्चितध्वजः ईश्वरांशः स्वयं ज्ञातः पार्वती गर्भसम्भवः शुचिरां मातृगर्भस्थो गर्भवैष्णवसंस्कृतः ब्रह्मचारीन्द्रभजितः सर्वविद्याविशारदः मातृगर्भस्थनरनो हरिध्यानपरायणः श्रोणनक्षत्रजः सूर्य गिलिनः कपिवल्लभः वज्रदेही महाबाहुर्जगदाश्चर्यशैशवः कालेन सह युद्धार्थो कालदण्डप्रहारकः कालकिङ्करहारी च कालान्तकविर्मर्दनः नखायुधः सर्वजयो रणेश्वरो भुजायुधः शैलविक्षेपकभुजो सेवकः पाटघट्टनः वालपाशयुधो द्रष्टा युधः परमसाहसः निरायुधजयो योद्धा वनजी हीरपुङ्गवः अचेदसरसिर्भूता रक्षकोऽनन्तविग्रहः ईशानविग्रहः किन्न नरेशो गन्धर्वनाशनः अद्रिभिन्मन्त्रकृद्भूता स्नेहन्मेघनिर्जितः पुरन्दरधनुश्छेता मातले मदभञ्जनः ब्रह्मास्त्रस्तम्भनो रौद्र बाणनिर्हरणोऽनिलः ऐरावता बलोच्छेदी वृत्तारे बाहुभञ्जनः योगनिद्रासक्रिमना जगत्संहारकारकः विष्णोरागमनोपायः कारणः पुनरुज्झितः नक्तञ्चराहितो धर्ता सर्वेन्द्रियजितः शुचिः स्वबलाबलसंज्ञातः कामरूपी महोन्नतः पिङ्गलाक्षो महाबुद्धिः सर्वस्त्रीमातृदर्शकः वनेचरो वायुवेगी सुग्रीवराज्यकारणः वालीहननकृत्प्राज्ञः रामेष्टः कपिसत्तमः समुद्रतरणच्छाया ग्राहावीक्षूरशक्तिः सीतासुवेषणः शुद्धो पावनः पवनो नलः अतिप्रविद्धो गुणवान् जानकी शोकनाशनः दशग्रीववनोत्पाटी वनपालकनिर्जितः बहुरूपो बृहद्रूपो जरामरणवर्जितः रक्तकुण्डलधृग्धीमान् कनकाङ्गसुरारिहा वक्रनासो सुरघ्नश्च राजोहासहरूपधृक् शार्दूलमुखजिद्वङ्ग रोमहा दीर्घजिह्वजित् रक्तरोह्माह्वरयरिपुः शतजिह्वाख्यसूदनः।